पठामि। अहम् आदर्श विद्यालय गंगोत्री गढ़वाल राजकीय बालिका इंटर कॉलेज पिथौरागढ़स्य छात्रा अस्मि। अहम् उत्तराखंड संस्कृत अकादमी द्वारा समायोजित संस्कृत वाद विवाद प्रतियोगितां पक्षे स्वकीय विचारान् आदाय मंचमागतास्मि। अस्माकं शीर्षकः नूतन शिक्षानीतौ संस्कृतस्य महत्त्वं वर्तते। नूतन शिक्षानीतौ संस्कृतम् आधुनिक युगस्य अनुरूपेण समाज उपयोगी च निर्मातुं प्रयत्नं कृतम्। नूतन शिक्षानीतौ संस्कृत भाषायाः विकासाय प्रयत्नः येन आगमन काले संस्कृतस्य प्रसारः भविष्यति। तेन अनुसारेण संस्कृतं न केवलं विश्वस्य प्राचीनतमा भाषा अस्ति, अपितु वैज्ञानिक आधारे अपि एकः परिमार्जित भाषा अस्ति। संस्कृत भाषा भारतस्य प्राणभूता भाषा अस्ति। संस्कृत विद्यापीठे ब्रह्मलीन महन्तं दिग्विजयनाथः अकथयत् राष्ट्रीय शिक्षानीतौ 2020 अस्याः समावेशः कृतः। राष्ट्रीय शिक्षानीतौ ईदृशी सर्वप्रथमा नीतिः अस्ति यत् संस्कृतं विशेष महत्त्वं ददाति। अधुना संस्कृतस्य छात्रा अपि चिकित्सक वैज्ञानिक भवितुं शक्नोति व इयं भाषायाः महत्त्वं विदेशी राज्येषु अपि अस्ति। मान्या संस्कृत भाषा देवभाषारूपेण अस्माभिः सम्मान्यते। संस्कृत भाषा एव अस्माकं भारतीय संस्कृतेः आधाररूपा वर्तते। भारतीय इतिहासस्य विविध चरणेषु भारतीयतां संरक्षितुं भारतेषु नवोत्साहं संभरितुं च संस्कृतम् एव सहायकम् आसीत्। नासा स्वानुसन्धानमाध्यमेन इदं प्रतिपादितवान् यत् संस्कृत कम्प्यूटरस्य कृते सर्वोत्तमा भाषा अस्ति। भविष्ये निश्चितरूपेण संस्कृत भाषायाः प्रसारः तीव्रः भविष्यति। येन माध्यमेन संस्कृतस्य स्वर्णिम कालः आगमिष्यति। राष्ट्रीय शिक्षानीतौ 2020 अस्याः समावेशः कृतः। विद्यालये शिक्षायाः अपि त्रिभाषासूत्रस्य प्रचलनं भविष्यति। अस्मिन् सूत्रे संस्कृतस्य स्थानम् अपि अस्ति। त्रिभाषासूत्रानुसारे द्वयभाषा भारतीय भविष्यति। अत्र संस्कृतम् अपि विकल्पः भविष्यति। उच्चकक्षायाम् अपि छात्रा एकः विषयरूपेण संस्कृतं ग्रहीतुं शक्नोति। येन प्रकारेण प्राथमिक स्तरात् उच्चकक्षापर्यन्तं संस्कृत शिक्षकाणाम् आवश्यकता भविष्यति। यः संस्कृतस्य क्षेत्रे रोजगाराणाम् अवसरं प्राप्नोति। विस्तृत साहित्यम् अस्य सांस्कृतिक वैज्ञानिक महत्त्वं च दृष्ट्वा संस्कृतं राष्ट्रीय शिक्षानीतौ मुख्यधारायाः योजनस्य प्रयासं करिष्यति। एतेषाम् अध्ययनेन भारतवर्षस्य प्राचीनधर्मस्य आयुर्वेदस्य परिचयः प्राप्यते। आधुनिक समय संस्कृतं गणित विज्ञान खगोल दर्शन योगादि विषये सह संयुक्त भविष्यति। येन कारणेन विज्ञान तकनीकी वाणिज्य शङ्काय अपि संस्कृतं पठितुं शक्नोति। संस्कृत भाषा यथैव लिख्यते तथैव पठ्यते। धन्यवादः। जयतु संस्कृतं जयतु भारतम्। सर्वेभ्यो नमो नमः। मम नाम अनुशिका सोन अस्ति। अहम् एकादशं कक्षायां पठामि। अहम् आदर्श विद्यालये गंगोत्री गढ़वाल राजकीय बालिका इंटर कॉलेज पिथौरागढ़स्य छात्रा अस्मि। अहम् उत्तराखंड संस्कृत अकादमी आयोजित संस्कृत वाद विवाद प्रतियोगिता विपक्षे प्रतिभागं करोमि। अस्माकं शीर्षक नूतन शिक्षानीतौ संस्कृतस्य महत्त्वं वर्तते अस्ति। महोदया महोदय मम सखी प्राची कथयति यत् संस्कृत भाषा महत्वपूर्ण भाषा अस्ति व इयं भाषा आधुनिक दृष्टेन महत्वपूर्णा अस्ति, परन्तु वास्तविकता किञ्चित् अप्रमस्ति। संस्कृतस्य क्षेत्रं प्रति कोऽपि न रुच्यते। जनाः हीनभावनया इयं भाषा प्रति दृष्यन्ते। संस्कृतं भाषा पण्डितानां भाषा वदन्ति। केवलं धार्मिक कर्मकाण्डेषु तस्याः प्रयोगाः भवन्ति। रोजगारस्य क्षेत्रे तस्य महत्त्वः न्यूनः वर्तते। राष्ट्रीय शिक्षानीतौ संस्कृत भाषायाम् उल्लेखः तु अस्ति, किन्तु धरातले अस्य कोऽपि महत्त्वः न दृश्यते। आङ्ग्लभाषा अन्ताराष्ट्रीय भाषा अस्ति। देश विदेशे अस्मिन् भाषायाः प्रयोगः व्यावहारिक भाषारूपेण भवति, संस्कृतस्य न। यदा संस्कृत पाठकः बहिर्देशं गमिष्यति सः वार्तालापे असमर्थः भविष्यति। तस्याः सर्वकार्येषु व्यवधानम् उत्पद्यते। तस्य विकासः अवरुद्धः भविष्यति। संस्कृत जनसाधारणस्य भाषा नास्ति। सर्वे जनाः जानन्ति। वयं स्वसमाजे
एकविंशति सद्या कौशल स अग्रसर भविष्यामः न पुरातन परंपरासु गणितीय तार्किक वैज्ञानिकतायाः विकासेन आधारेण वर्धितुम् इच्छामि तकनीकी आधारेण शिक्षायै भारतस्य विकासः सम्भवं भविष्यति महोदय मम सखी प्राची कथयति नासा स्वानुसन्धानेन प्रतिपादितवान् यत् संस्कृत कम्प्यूटरस्य कृते सर्वश्रेष्ठ भाषा अस्ति किन्तु इदं न प्रतिपादितवान् एतत् कथं सम्भवं भविष्यति यत्र तत्र तु वैदेशिक भाषाणां महत्त्वं दृश्यते समाजे संस्कृतस्य प्रति कोऽपि रुचि न लेभते संस्कृतस्य क्षेत्रे रोजगारस्य विकासः न्यूनः सन्ति ईदृशी भाषा पठनायाः को लाभः येन वयं रोजगार न प्राप्नोमि सः अस्माकं व्यवहारस्य साधनं नास्ति अनेकाः ईदृशी विद्यालयाः सन्ति यत्र संस्कृतपदः न सर्जितः यदा छात्राः पठितुम् इच्छामः तदापि ते संस्कृत पठितुम् असमर्थाः भविष्यामः संस्कृतस्य अध्यापकाः न्यूनाः सन्ति अस्माकम् उदाहरणम् अस्माकं जनपदे अस्ति अहं पृच्छामि राष्ट्रीय शिक्षा नीतौ संस्कृतस्य किं महत्त्वम् अस्ति यदि धरातले इदं कार्यं न करोति अहं पृच्छामि राष्ट्रीय शिक्षा नीतौ संस्कृतस्य किं महत्त्वम् अस्ति यदि धरातले इदं कार्यं न करोति कथनमात्रेण किमपि भवितुं न शक्नोति कथनमात्रेण किमपि भवितुं न शक्नोति नूतन शिक्षा नीतौ त्रिभाषासूत्रे संस्कृत विकल्परूपेण एव अस्ति अनिवार्यविषयेण अस्ति इदम् उपहासः तु अस्ति यदि संस्कृत पठितुं वयं तत्पर भविष्यामः तर्हि विकासस्य प्रतिस्पर्धा वयं विमुख भविष्यामः नूतन शिक्षा नीतौ संस्कृतस्य किमपि महत्त्वं नास्ति संस्कृत केवलं वेद भाषा शास्त्रीय च भाषा वर्तते महोदय संस्कृतस्य विदुषां वचनमस्ति संस्कृतं संस्कृतेर्मूलं ज्ञानविज्ञानवारिधि संस्कृतं संस्कृतेर्मूलं ज्ञानविज्ञानवारिधि वेदतत्त्वार्थानुसारं लोकालोककरं शिवम् किं वयं भारतीयाः एतदनुसार आचरण कुर्मः नहीं कदापि नहीं धन्यवाद।